कार्यक्रम के शुरू में ये जो पावन नगरी है उसकी शुरुआत मैं एक ऐसे आर्टिस्ट के साथ करना चाहता हूं जो इस धरती की मिट्टी की खुशबू उनकी सांसों में Я субтитров а i'm య గణాధ్యక్షాయ ధీమీ గుణశరీరాయ గుణవందితాయ గువందితాయాలాయ ధీమహీ ఐ వాంట్ సీ గివ్ మీ దర్ ఇంట్ कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय बालचन्द्राय श्रीगणेशाय धीमहि हे कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय भालचन्द्राय श्रीगणेशाय धीमहि మరి జా ఇదా రే బానే బాని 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 బ మరి మరి బమాని బ మరే మరే నిజామ चतुराय गानप्राणाय गानान्तरात्मने गानोत्सुकाय गानमन्ताय गानोत्सुकमनसे गुरुपूजिताय गुरुदैवताय गुरुकुलस्थाय दे गुरुविक्रमाय दुहप्रवराय गुरवे गुणगुरवे गुरुदैत्यकलक्षेत्रे गुरु गुरुपुत्र परित्रा गुरुपाकण्डगाय गीतसाराय गीत तत्त्वाय गीतगोत्राय धीमहि गूढगुल्पाय गन्धमत्ताय गोजय पराय धीमहि गुणानीताय गुणानीचाय गुण कदन्ताय वक्रतुण्डाय गौरीतनयाय धीमहि गजेशानाय गणनान्त्व गणपतिगृंहवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पत आ न सीतसादनम् आसत्येन रजस वर्तमानो निवेशयन्नमृतम् मर्त्यम् च नसवितारथेदा स देवो याति भुवना विपश्यन् अग्निम् दोतम् वृणीमहे होतारम् विश्ववेदसम् अस्य यज्ञस्य सुक्रतुम् येषामीशे पशुपतिः पशूनाञ्चतुष्पदमुत चद्विपदा निष्क्रीतोऽयञ्ज्यज्ञियम् भागमेतुरायस्पोषायजमानस्य सन्तु ओ अधिदेवता प्रत्यधिदेवता सहिताय आदित्याय नमः ओ आप्यायस्व समेतु ते विश्वतः सोम वृष्णियम् भव अप्सु मे सोमो अब्रवेदन्तर्विश्वानि भेषजा अग्निम् च विश्वशम्भुवमापश्च विश्वभेषजीः गौरे मीमायसलीला एकपदी द्विपदि स चतुष्पदी अष्टापदी नवपदि बभूवुषी सहस्राक्षरपरमे व्योमन् ओ अधिदेवता प्रत्यधिदेवता सहिताय सोमाय नमः ओ अग्निर्मूर्ध् दिवः ककुत्पतिः पृथिव्या अयम् अपागुम् रेतागुम्सि जिन्वती स्यो ना पृथिविभवा नृक्षरनिवेशनी यच्छ नः शर्म क्षेत्रस्य पतिना वयगुम् हि जयामसि गामष्पम् पोषयित्मासनो मृडातीदृशे ओ सहिताय अङ्गारकाय नमः ओ उद्बुद्ध्यस्वाग्ने प्रतिजागृह्येण मिष्टा पूर्ते स गुंसु च पुनः कृण्वस्त्वापितरम् युवानमन्वा तागुंसेत्वयितम् तुमेतम् इदम् विष्णुर्विचक्रमेऽत्रेधा निदधे पदम् समूढमस्य मूढमस्य सुरे विष्णो रराटमसि विष्णो ओः पृष्ठमसि विष्णोऽस्न्यत्रेस्थो विष्णो स्यूरसि विष्णो अर्ध्रुवमसि वैष्णवमसि विष्णवे त्वा सहिताय बुधाय नमः ओ बृहस्पते अतियदर्यो अर्हाद्युमद्विभाति क्रतुमज्जनेषु यद्धीत यच्चपसर्त प्रजात तदस्मासु द्रविनन्द्ये चित्रम् इन्द्रमरुत्व इह पाहि अपि तव प्रणीति तव शूरशर्मन्नावि विवासन्ति कवयः सु ब्रह्मजज्ञानम् प्रथमम् पुरस्ताद्विश्रीमतः सुरुचो वेन आवहा स उपमा अस्य विष्ठा सतश्च योनिमसतश्च विवहा अधिदेवता प्रत्यधिदेवता सहिताय बृहस्पतये नमः ओ प्रवः शुक्राय भरद्वं भरद्वम् अव्यम् मतिम् चाग्नये सुपूतम् यो मानुषा जनो गुंषी अन्तर्विश्वानि विद्मना जिगाति इन्द्राणी मासुनारिषु सुपत्नीमहमश्रवम् न ह्यस्य अपरम् च न जरसामरते पतिः इन्द्रम्बो विश्वतस्परिहवामहे जने एभ्यः अस्माकमस्तु केवलः ओम् अधिदेवता प्रत्यधिदेवता सहिताय शुक्राय नमः ॐ शन्नो देवीरभिष्टय आपो भवन्तु पीतये शयोरभिस्रवन्तु नः प्रजापतेन त्वदेतान्यो विश्वजातानि परिता बभूव कामास्ते जुगुमस्तन्नो अस्तु वयग्रिस्यमपतयोरयीणा यमयमप्रस्तरमाहिसीदाङ्गिरोभिः पितृभिः संविधानः आत्वा मन्त्रा आः कविशस्तावहन्ते न राजन् हविषमादयस्व ओ अधिदेवता प्रत्यधिदेवता सहिताय शनैश्चराय नमः ॐ कयानश्चित्र आभुवदूती सदा वृधः सखा कया, कया सचिष्ठया वृता आयङ्गौः पुनः पितरम् च प्रयान्सुवः यत्ते देवे निरृतिरबबन्धदामग्रीवास्वविचर्त्यम् इदम् ते तद्विश्याम्यायुषोणमध्यादथा जीवः पितुमद्धि प्रमुक्तः ओ अधिदेवताप्रत्यधिदेवतासहिताय नाहवे नमः केतुम् केतवे, के पेशो मर्या अपेषसे समुषद्भिरजायथाः ब्रह्मा देवानाम् पदवेः कवीनामृषिर्विप्राणाम् मयिषो मृगाणाम् श्येनो गृधिरा नागस्वधितिर्वनागुम् सोमः पवित्रमत्येति रेभङ्गे स चित्रचित्रञ्चितयन्तमस्मे चित्रक्षत्रचित्रतमम् मयोधा चन्द्रम् मृगिम् पूर्वीरम् बृहन्तम् चन्द्र चन्द्राभिर्गृणते यू ओ प्रत्यधिदेवता सहितेभ्यः केतुभ्यो नमः आदित्यादिनवग्रहदेवताभ्यो नमो नमः